सङ्क्रमणम् सङ्क्रमणम् संस्कृतसङ्क्रमणम् सङ्क्रमणम् सङ्क्रमणम् संस्कृतसङ्क्रमणम्। వందే సంస్కృతమాతరం. సర్వేభ్యః సుప్రభాతం. స్వస్తి శ్రీ శార్వరి కార్తీక శుక్ల సప్తమ్యాః శనివాసరస్య తదను వింశత్యుత్తర ద్విసహస్రవర్షస్య నవంబర్ 21 దినాంకస్య వార్తాసు భవతాం సర్వేషాం హార్దం స్వాగతం. ఇయం సంస్కృత భారతి తెలంగాణ. సంప్రతి వార్తాः శ్రూయంతాం. ప్రవాచకः అంబాళం పార్థసారథిः, వార్తా సంపాదకः శ్రీ సామల మోహనः. అద్యతన వార్తాः. అమెరికా, యూరోప్ ఇత్యాదిషు దేశేషు కరోనా ద్వితీయోర్మిः ఆరబ్ధాయాం సతి కరోనా ప్రపీడితానాం సంఖ్యా అభివర్ధతే. తేషు దేశేషు పునః కరోనా గృహనిర్బంధం అర్థాత్ లాక్డౌన్ ప్రారబ్ధవంతः. తస్మాత్ అధికారిణः తేషు దేశేషు విద్యమానాన్ వైదేశికాన్ స్వదేశం ప్రతి ప్రేషయంతः సంతి. अस्मिन् सन्दर्भे सहस्रशः भारतीयाः अपि स्वदेशं प्रति आगच्छन्तः सन्ति. 2008तमे वर्षे अभिभूत मुम्बई नगरस्य विस्फोटन दुर्घटनायाः मूलसूत्रधारिणे पाक् आतङ्कवादिने लश्करे तोयिबा संस्थायाः प्रमुखाय हफजी सईद दुर्जनस्य उपरि पाकिस्तान् न्यायालयः 10 वर्षाणि यावत् कठिन कारागारशिक्षां समस्थापयत्. भारते अपि करोना द्वितीयोर्मिः अभिवर्धनकारणात् राज्यसर्वकाराः स्वीयराज्येषु पुनः गृहनिर्बन्धं संस्थापनाय प्रयतन्ते. गुजरात राज्यसर्वकारः अहमदाबाद नगरे परिस्थितिं नियन्त्रणे आनयनाय ह्यः रात्रौ 9 वादनतः अद्य प्रातः 6 वादनपर्यन्तं पूर्णतया लाक्डौन् प्राकटयत्. तथैव महाराष्ट्रराज्यसर्वकारः स्वीयराज्ये डिसेम्बर् 31 दिनाङ्कपर्यन्तं सर्वविध विद्यालयानां पिधानाय निर्णयं स्व्यकरोत्. ह्यः आन्ध्रप्रदेशस्य कर्नूल जनपदे तुङ्गभद्रानद्याः पुष्कराणि मुख्यमन्त्री श्रीमान् जगन्मोहन रेड्डी वर्यः विशेषपूजाः कृत्वा प्रारब्धवान्. एतानि पुष्कराणि ह्यः आरभ्य आगामि डिसेम्बर् 1 दिनाङ्कपर्यन्तं प्रचलन्ति. तथैव तेलङ्गाणायां तुङ्गभद्रानद्याः पुष्कराणि मन्त्री श्रीनिवासगौड महोदयः प्रारब्धवान्. आन्ध्रप्रदेशे तेलङ्गाणायाञ्च बीजेपी दलस्य सम्पूर्ण साहाय्यं करिष्यामः इति जनसेनाधिनेता श्रीमान् पवन् कल्याण महोदयः अवोचत्. भाग्यनगरस्य बृहन्नगरपालिकायाः निर्वाचनसन्दर्भे एतावता ये जनसेनादलस्य पक्षतः नामिनेशन् संस्थापयन् ते सर्वे अपि स्वीय नामिनेशन् निरस्तीकुर्वन्तु इत्येवं समसूचयत्. पी.वी. नरसिंहरावर्यस्य संस्मरणार्थं पत्रवाहनविभागस्य मुद्रिकासु पी.वी. वर्यस्य चित्रमुद्रिका मुद्रापयन्तु इति तेलङ्गाणा मुख्यमन्त्री श्रीमान् कल्वकुंट्ल चन्द्रशेखररावर्यः भारतराष्ट्रपतिः श्रीमान् रामनाथ कोविन्द वर्याय लेखं व्यलिखत्. तथैव केन्द्रसर्वकार उद्योगार्थं विलिख्यमानाः विविध परीक्षाः प्रान्तीयभाषासु अपि भवेयुरिति च प्रधानी मोदी वर्याय अपि लेखं व्यलिखत्. भाग्यनगरस्य बृहन्नगरपालिकायाः निर्वाचने विविध राजनैतिक दलनायकाः स्वीयप्रचारं प्रारब्धवन्तः. ह्यः केटीआर् वर्यः अस्मिन् निर्वाचने 100 यावत् स्थानानि टीआरएस् प्राप्तुं शक्ष्यति इत्यवोचत्. मजलीस् दलस्य सहकारेण एव टीआरएस् अग्रे प्रचलति इत्येवं बीजेपी राज्याध्यक्षः विमर्शनम् अकरोत्. अधुना अनयोः मध्ये वाग्विवादः प्रचलन्नस्ति इति वार्ताः. अद्यतनं सुभाषितम्. नास्ति कामसमो व्याधिः, नास्ति मोहसमो रिपुः, नास्ति क्रोधसमो वह्निः, नास्ति ज्ञानात् परं सुखम्. भावः: अस्मिन् लोके कामसदृशः व्याधिः न वर्तते, मोहसदृशः शत्रुः नास्ति, कोपसदृशः अग्निः न वर्तते, ज्ञानसदृशं च सुखं च नास्ति। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। संस्कृतं मम जीवनस्य गौरवं, संस्कृतं मम देशस्य वैभवम्।